नमः अर्कपुष्पं पूजयामि सर्वाय देवाय नमः कम्पकपुष्पं पूजयामि ईशानाय देवाय नमः नागपुष्पं पूजयामि पशुपतये देवाय नमः सन्ध्यावत्तपुष्पं पूजयामि रुद्राय देवाय नमः आकरपुष्पं पूजयामि रुद्राय देवाय नमः बृहदेपुष्पं पूजयामि भीमाय देवाय नमः हरवीरपुष्पं पूजयामि नागे देवाय नमः द्रोणपुष्पं पूजयामि भवस्य देवस्य पत्न्यै नमः अर्कपुष्पं पूजयामि सर्वस्य देवस्य पत्न्यै नमः कम्बकपुष्पं पूजयामि ईशानस्य देवस्य पत्न्यै नमः नागपुष्पं पूजयामि पशुपते देवस्य पत्न्यै नमः सन्ध्यावत्तपुष्पं पूजयामि रुद्रस्य देवस्य पत्न्यै नमः।